शोणी कोणशतं शपालनकलादुर्वारगर्वाणलक्षुद्यक्षुद्र नरेन्द्रचाटुरचना धन्यान्न मन्यामहे देवं सेवितुमेव निश्चिनुमहे योऽसौ दयालुः पुरा धानामुष्टिमुचे कुचेलमुनये दत्ते स्म वित्तेशताम् शिलं किमनलं भवेदनलमोदरं बाधितुम् पयः प्रसृतिपूरकं किमु न धारकं सारसम् अयत्नमलमल्लकं पथि पटच्चरं कच्चरं भजन्ति विबुधा मुधा ह्यः कुक्षितः कुक्षितः ज्वलतु जलधिक्रोडक्रीडति कृपीडभवप्रभा प्रतिभटपटुज्वालामालाकुलो जठरानलः तृणमपि वयं सायं सम्फुल्लमल्लिमतल्लिका परिमळमुचा वाचा याजामहे नमहीश्वरान् दुरीश्वरद्वारबहिर्वितर्दिका दुरासिकायै रचितोऽयमञ्जलिः यदञ्जनाभं निरपायमस्ति मे धनञ्जयस्यन्दनभूषणं धनम् शरीरपतनावधि प्रभुनिषेवणापादनात् अबिन्धन धनञ्जय प्रशमदन्धनं दन्धनम् धनञ्जय विवर्धनं धनमुदूढ गोवर्धनं सुसाधनमबाधनं सुमनसां समाराधनम् नास्ति पित्रार्जितं किञ्चित् न मया किञ्चिदार्जितम् अस्ति मे हस्ति शैलाग्रे वस्तुपैतामहं धनम्।